यस. ओके. श्री हरी वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्. यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवे वेदे साङ्गपदक्रमोपनिषदे गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तन्न विदुःसुरासुरगणा देवाय तस्मै नमः. देवाय तस्मै नमः. श्री गणेशाय नमः. ओम श्री परमात्मने नमः. अथ श्री विष्णु सहस्रनाम स्तोत्रम्. यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. नमः समस्तभूतानामादिभूताय भूते अनेकरूपरूपाय विष्णवे प्रभविष्णवे. वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत. युधिष्ठिर उवाच किमेकं देवतल्लोके किं दैवतल्लोके किं वापैकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्. को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्. भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽस्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्. ध्यायन् स्तुवन्नमस्संश्च यजमानसतमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्. लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथम् अद्भुतं सर्वभूतभवोद्भवम्. एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षो स्तवैरर्चन्नरः सदा परमय्यो महत्तेज परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणां पवित्रयो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलये यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्. यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये. ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंह श्रीमान् केशव पुरुषोत्तमः सर्वशिवस्तानुर्भूतादिर्निधिरव्ययः संभवो भावनो भक्ता प्रभो प्रभुरीश्वर स्वयंभू शंभुरादित्य पुष्कराक्षो मास्वन अनादिनिधनो दाता विधाता धातुरुत्तमा अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्रष्टा स्तविष्टस्तविरो ध्रुव अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दन प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापति
हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभव अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा समितः समा अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिकृतिश्रवा अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदो व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्विंह चतुर्दंष्टचतुर्भुज भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशु अमोघ श्रुतिरुर्जितः अतीन्द्र संग्रह सर्वो धृतात्मा नियमो यमः वैद्यो वेद्य सदा योगी विरहा माधवो मधु अतीन्द्रियो महामायो मोहोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाभूतिः अनिर्देश्य वपु श्रीमान् अम्यात्मा महादिदृक् महेश्वासो मयि भर्ता श्रीनिवास सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभ प्रजापति अमृत सर्वदृक्सिंह संधाता संधिमास्तिरः अजो दुर्मर्शन शास्त्र विश्रुतात्मा सुरार्या गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्तद्वि वाचस्पतिरुदारदि अग्रणी ग्रामणी श्रीमान न्यायो नेता समीरना सहस्रमिर्जा विश्वात्मा सहस्राक्ष सहस्रपाठ आवर्तनो निवृत्तात्मा संवृत संप्रमर्दन अज सर्वेश्वर सर्वादिरच्युता वृषा कपिरमी यात्मा सर्वयोग विरक्ता वसुर्वसुमना सत्य समात्मा संवित समाह अमोघ ताई ताई असं घ्या ना 38व्या घ्या तुमचं वेगळं विश्व सत्कर्ता सत्कृत साधू जन्मुर्नारायणो नरा असंख्य प्रमेयात्मा विशिष्ट स्थिती सिद्धार्थ सिद्ध संकल्प सिद्धी साधन वृषाई वृषभो विष्णुर वृषपर्वा वृषोधरा वर्धनो वर्धमानश विविक्त श्रुती सागरा सुभुजो दुर्धरो वाग्मी महेंद्रो वसुदो वसु नैकरूपो ब्रधूप शिपिविष्ट प्रकाशना ओजस्तेजो धृतिधर प्रकाशात्मा प्रतापना वृत्तस्पष्टाक्षरो मंत्र चंद्रांशुर भास्कर द्विती अमृतांशुभो भानु शशबिंदु सुरेश्वर औषधं जगत सेतु सत्य धर्म पराक्रमा भूत भव्य भवन्नाथ भवन पावनो नलः कामः कामकृत्कांत काम काम प्रद प्रभु युगाधिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्त रूपश्च सहस्रजितनंतजित इष्टो विशिष्ट विशिष्टिष्ट शिखंडी नौशो ऋषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कंदधरो दूर्यो वरदो वायुवाहना वासुदेवो बृहद्भानु आदिदेव पुरंदरः अशोकस्तार शूर शौर्य जनेश्वर अनुकूल शतावर्त पद्मी पद्मनिवेक्षणा पद्मनाभो रविंदाक्ष पद्मगर्भ शरीरभृत मद्विरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुल शर्वो भीम समयज्ञो अविरहरि सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् नमिताशनः उद्भवशोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो भुवः आवाज येतोय ना होतं येतं व्यवसाय स्थान संस्थान स्थान दो ध्रुवा परमदि परम स्पष्ट पुष्ट पुष्ट सुभीक्षणा रामो विरामो विरजो मार्गो नयो नयो नया वीर शक्तिमता श्रेष्ठो धर्मो धर्म विदुत्तमा वैकुंठ पुरुष प्राण प्राणद प्रणव पुतु हिरण्य गर्भ शत्रुघ्नो व्याप्तो वायुरदुक्षजा ऋतुसुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणा
विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधना अनिर्विण्णः सविष्टो भूर्धर्मयुतो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः समिहना यज्ञोमेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः श्वापनशोषो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वच्ची रत्नगर्भो धनेश्वरा धर्मकुद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रं शूरविधाता कृतलक्षणा गभस्ति नेमि सत्त्वस्थ सिंहो भूतमहेश्वरा आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वताम्पति विजयो विनयिता साक्षी मुकुन्दो मितविक्रमा अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजोमार स्वाभावयोजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः पतिः त्रिपदस्त्रिदशादक्षो महाशृंग कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो मुक्तचक्रगदाधरः वेदास्वाङ्गोजित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षे पुष्कराक्षो मामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुदण्डाखण्ड परशुर्दारुणो द्रविण प्रदाद निस्पृक् सर्वदुर्व्यासो वचस्पति त्रयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्त्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमगुच्छिवा श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीपतिः श्रीमतौ वरः श्रीदश श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयक्षयः स्वक्षस्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वरा विजितात्मा विधेयात्मा सत्सिद्धिच्छिन्न संशया उदीर्ण सर्वतच्चक्षु अनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितस्कुम्भो विशुदात्मा विशोधनः अनिरुद्धो प्रतिरथ पद्युम्नो मितविक्रमः कालनेमिन्यावीर शूरविशूर जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालो कामिकांत कृतागमा अनिर्देश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मवित् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा मोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तवस्तवपि यस्तो स्तुतिस्तोतारण प्रियः पूर्ण पुरैता पुण्य पुण्य कीर्तिरनामया मनोजवस्तीर्थकरो वसुदेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हवी सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृष्टो दुर्धरोक्ता पराजितः विश्वमूर्तिर्मूर्तिर्दीप्तमूर्तिर्नमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनेकस्सवक्किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गदिः विरहाविषमशून्यो धृताशीलचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधा धराधरः
तेजो वृषो धृतिधर सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांग शुभांगो लोकसारंग सुतंतुस्तंतुवर्धना इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमा बुद्ध्वा सुंदर सुंदो रत्ननाभ सुलोचना अर्कोवाजस्तन शृंगी जयंत सर्व विजयी सुवर्णबिंदुराक्षोभ्य सर्व वागीश्वरेश्वरा महारुदो महागतो महाभूतो महानिधी कुमुद कुंदर कुंद पर्जन्य पावनो विलः अमृतांशोमृतो सर्वज्ञ सर्वतोमुखः सुलभ सुव्रत सिद्ध शत्रुजित शत्रुतापनः व्यग्रदो दुर्बरो स्वस्थ चाणुरांजनिषूदनः सहस्राष्टि सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिरनगोचिन्तो भयकृद् भयनाशनः अनुर्वृषस्तुलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्राङ्वंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रवणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्म परायणः अभिप्राय प्रियारोर प्रियकृत प्रीतिवर्धनः व्याय गति ज्योतिष सुरुचिर्हुतभुग्विभुः रविर्विरोचन सूर्य सवितार विलोचनः अनंतो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः आरोद्र कुंडली चक्री विक्रमी उर्जित शासनः शब्दातिगत शब्दसः शिशिरः शर्वरीकरः आक्रूर पेशलो दक्षो दक्षिणक्षमिनौवरः विद्वत्तमो वीतभय पुण्यश्रवण कीर्तना उत्तारणो दुष्कृतिया पुण्यो दुःस्वप्ननाशना विरह रक्षण संतो जीवन पर्यवस्थितः अनंत रूपोऽनंत श्री विदित मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिरागदः जननो जन जन्मादिर्भीमो भीम पराक्रम आधार निलयो धाता पुष्पासु प्रजगर ऊर्ध्वः सत्पथाचार प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः स्वामगायनः देवकी नन्दनस्त्रष्टा क्षितिज पापनाशनः शंख नंदकी चक्री शारंग धन्वा गदाधरः रथांगपाणि रक्षोभ्य सर्व प्रहरणायुधः शंखन नंदकी चक्री शारंग धन्वा गदाधरः रथांगपाणि रक्षोभ्य सर्व प्रहरणायुधः सर्व प्रहरणायुध ओम नमः। जय श्री कृष्ण। जय श्री कृष्ण दादा. जय श्री कृष्ण. या ते थोडा कॅमेरा तुम्ही खूप थोडं हा बरं. ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहो वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः
प्रमेयो ऋषिकेशः पद्मनाभो प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजा भवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सर्वाधिरच्युतः प्रशाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसु वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्विभुवः चतुर्दंष्ट्रश्चतुर्भुजः बृहजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनश्चास्ता विश्रुतात्मा सुरारिः गुरुर्गरु गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश्चिपिविष्टः प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः क्रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः औषधे जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत योगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतिथः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितेञ्जयः
विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवः क्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्स उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखस्तु क्षमस्तु घोषः सुखदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्सो वशो व्यापी नैकात्मा नैककर्म कृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मे सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामना भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो दारुणो द्रविणप्रदः दिविस्फुक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामासां गस्साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गश्चान्तिदसृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छुवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतामूरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः सक्षःसङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिन्यः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोता
रणप्रियः पूर्णपूरयिता पुण्यः कीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु सुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्शताननः एकोनैकस्सवकः यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशील क्षीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधुक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताङ्गुरः प्रगृहो निगृहो व्यग्रो स्नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः समा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः ऋतुः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः मृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थश्चानुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृत् भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमशमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग् रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमी ऊर्जितशासनः शब्दातिगशब्दसः शिशिरशर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदुषो व्यादिशो विदिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध
ओम नम इति. जय श्रीकृष्ण दादा.